नमः संस्कृताय मित्राणि साम्प्रतं संस्कृत समाचारं भवन्तः सर्वे शृण्वन्तु। मुख्य नौकाधिकारी चितः नवदेहली उप नौवैधिकं दिनेश के त्रिपाठी वर्यं भारतीय नौसेवायोगस्य मुख्याधिकारी रूपेण केंद्र सर्वकारः नियुक्तिम् अकरोत्। प्रस्तुत नौवैधिकस्य हरिकुमार वर्यस्य अधिकारावधिः अस्य मासस्य 30 दिनाङ्के परिसमाप्यते। दिनेशः इतः पूर्वं ध्वजाधिकारी सेनापति कार्यं निरवहत्। श्रोतारः अग्रे सरामः। अमेरिकाधिकारिणां शंका वाशिंगटन इस्फहान मध्ये महास्फोट शब्दः श्रोता अस्मिन्नेव समये इस्रेलस्योपरि प्रवृत्तक्रमणाय प्रति आक्रमणम् अकरोत् इति अमेरिका माध्यमः वार्तां प्राकाशयत्। ईरान स्वस्य वायुरक्षण व्यवस्थां नैकेषु नगरेषु सक्रियाम् अकरोत् इति देशस्य अधिकृत प्रसारकानां कथनानन्तरं केन्द्र समीपे इस्फहान नगरे स्फोट शब्दः श्रोता इति वार्ता प्रसृता। श्रोतारः अग्रे सरामः। पश्चिम बंगाले लोकसभा निर्वाचने हिंसाचरणं कोलकाता लोकसभायाः निर्वाचनस्य प्रथमस्तरस्य मतदानं ह्यः शुक्रवासरे समारभत। एतन्मध्ये पश्चिम बंगाले अहितकारिणी घटना सम्प्रवृत्ता। कूचबिहार मण्डलस्य चन्मारी ग्रामे शिलाक्षेपणं कृत्वा मतदानभङ्गाय प्रयत्नः कृतः। बिहार अलीपुरद्वार जलपैगुड़ी लोकसभा क्षेत्रेषु शान्तियुतं मतदानं प्रचलत् अस्ति इति निर्वाचनाधिकारी प्रातः सूचयत्। तन्मध्ये एवं शिलाक्षेपणम् आरब्धम्। कूचबिहार अलीपुरद्वार जलपैगुड़ी क्षेत्रेषु केन्द्ररक्षकदलेन आहत्य 64 आरक्षकाः निर्वाचन कार्याय नियुक्ताः। तथापि शिलाक्षेपणं सञ्जातम्। बन्धिनो उद्योगं प्रापुः। 700 बन्धिनो उद्योगं प्रापुः। नवदेहली तिहार कारागारे विद्यमानाः 700 बन्धिनो होटेल उद्यमे उद्योगं प्रापुः। इतोपि 1200 बन्धिनः विविधोद्योगेषु प्रवेशाय प्रशिक्षणं प्राप्नुवन्तः सन्ति इति कारागृहाणां महानिर्देशकः संजय बनिवाल असूचयत्। कारागृहे नगराभिवृद्धि सचिव आलयस्य साहाय्येन कौशल अभिवृद्धि योजना गतवर्षे आरब्धा। कारागारतः बहिरागमने उद्यम संस्थान उद्योग नियुक्ति पत्रं दृष्ट्वा बन्धिनां मुखं विकसितं भवति सन्तोषेण इति सन्दर्शने अवदत्। सद्यः काले 300 रूप्यकाणां चौर्यं कृतवान् इति कश्चन युवको बन्धितः। सः कारागृहे 5 मासान् आसीत्। तन्निमित्तं सर्वकारः 1.20 रूप्यकं लक्षस्य व्ययम् अकरोत्। नरेला प्रदेशे 50-200 बन्दिभ्यः नूतन कारागारस्य निर्मितये 70-100 कोटि व्ययः क्रियमाणोऽस्ति। एतत् युक्तं वा? एतदपेक्षया बन्धिनां चलनवलनादिकं तेषां गृहे कार्यक्षेत्रेषु नियोजने जियो फेंसिंग दण्डनं कार्ये समानेतुं याचना कार्य। अधिक बन्धिनां मेलनार्थं ये केऽपि नागच्छन्ति तादृशेभ्यः पर्वदिनेषु तान् समालिङ्ग्य उपायन प्रदानस्य स्पर्शयोजना समारब्धा। बन्धस्य विमुक्तेः अनन्तरं तेषां स्थलं नियतरूपेण गत्वा कथं सन्ति किं कुर्वन्तः सन्ति विचारकरणस्य विमुक्त्यानन्तरं रक्षणं सेवारम्भस्य योजना वर्तते इति संजय बनिवाल अकथयत्। 21 राज्येषु मतदानं। नवदेहली समस्त लोकसभा निर्वाचनाय शुक्रवारे चालना लब्धा। प्रथम स्तरे
द्वयाधिक-100 लोकसभा क्षेत्रेषु मतदानं सञ्जातम्। एकविंशति राज्येषु केन्द्रप्रशासितप्रदेशेषु च 16.63 कोटि मतदातारः स्वाधिकारं मतदानद्वारा प्रादर्शयन्। 35.63 लक्षं जनाः प्रप्रथमतया मतदानम् अकुर्वन्। त्रिशति 3.51 कोटि मतदातारः 20तः 29 वर्ष वयसः सन्ति। प्रातः 7:00 सायं 6:00 पर्यन्तं मतदान प्रक्रिया सञ्जाता। निर्वाचनार्थं 18 लक्षं कर्मकराः नियुक्ताः। 9 केन्द्रमन्त्रिणः, 2 प्राक्तनमन्त्रिणो, 1 राज्यपाला च अभ्यर्थिनः सन्ति। डीएमके पक्षस्य कनिमोली, भाजपा पक्षस्य अण्णामलै प्रथमस्तरे निर्वाचने विद्यमानो प्रमुखस्पर्धिनौ 65% मतदानम् अभवत् इति ज्ञायते। नेदरलैंड मध्ये बालरामः वाराणसी काशीप्रदेशीयः कश्चन शिल्पी अयोध्यायां प्रतिष्ठापितस्य बालरामस्य सदृशं विग्रहम् अरचयत्। एषः विग्रहः नेदरलैंड देशस्य अमस्टरड्याम हनुमान मन्दिरे प्रतिष्ठापयिष्यते इति तत् ब्लिस फाउंडेशन असूचयत्। अयोध्यायां बालरामस्य प्रतिष्ठायाः अनन्तरं तादृशमेव विग्रह रचनायै समितिः असूचयत्। फेब्रुवरी 24 दिनाङ्कतः मूर्तिनिर्माणम् आरब्धवान् इति शिल्पी कन्नैयालाल शर्मा सूचयत्। हिंदू धर्म विषये विद्यमानानां मिथ्याकल्पनानां निवारणाय सर्वदेशेषु बालरामस्य विग्रहस्थापनाय समितिः अचिन्तयत्। प्रिय श्रोतारः, अद्यतनीयवार्ता अत्रैव समाप्यते। मिलामः पुनः अभिनववार्ताभिः सह श्वः। तावत् मङ्गलं भवतु। जय तु संस्कृतं, जय तु नमो।